स्थितः स कमलोद्भवः तव हि नाभिपङ्केरुहे कुतः स्विदितमम्बुधा उदितमित्यनालोकयन् तरीक्षणकुतूहलात् प्रतिदिशं विवृत्ताननः चतुर्वदनतामगात् विकसदष्टदृष्ट्यम्बुजा महार्णवविघूर्णितं कमलमेव तत्केवलं विलोक्य तदुताश्रयं तव तनुं तु नालोकयन् क एष कमलोदरे महति निस्सहायो ह्यहम् कुतः स्विदितमम्बुजं समजनीति चिन्तामगात् अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः सकलुनालरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढदी त्वदीयमतिमोहनं न तु कलेभरं दृष्टवान् ततः सकलनालिका विवरमार्गगोमार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषण्ण एकाग्रदीः समाधिबलमाददे भवदनुग्रहैकाग्रही शतेन परिवत्सरैर्दृढसमाधिबन्धोल्लसत् प्रबोधविशदीकृतः सकलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा व्यचष्टपरितुष्टदी भुजगभोगभागाश्रयम् किरीटमकुटोल्लसत् कटकहारकेयूरयूर्मणिस्फुरितमेकलं सुपरिवीतपीताम्बरम् कलाय कुसुमप्रभं गलतलोल्लसत्कौस्तुभं वपुस्तधै भावये कमलजन्मने दर्शितम् श्रुतिप्रकरदर्शित प्रचुरवैभव श्रीपते हरे जय जय प्रभो पादमुपैषितिष्ट्यादृशो कुरुष्वदीयमाशु मे भुवननिर्मितौ कर्मटाम् इति द्रुहिणवर्णित स्वगुणभंहिमा पाहि माम् लभस्व भुवनत्रयी रचनदक्षतामक्षताम् गृहाणमदनुग्रहं कुरु तपश्च भूयो विदे भवद्वकिल साधनी मयि च भक्तिरत्युत्कटेति उदीर्य गिरमाददा मुदितचेतसं वेदसम् शतं कृततपास्ततः सकलु दिव्यसंवत्सरान् अवाप्य च तपोबलम् अधिबलं च पूर्वादिकम् उदीक्ष्य किल कम्पितं पयसि पङ्कजं वायुना भवद्बलविजृम्भितः पवनपादसीपीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रववृते प्रजा निर्मितौ तथाविधकृपाभरो गुरुमरुत्पुरादीश्वर त्वमाशु परिपाहि मां पुरदयोक्षितैरीक्षितैः
सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द